सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। ग्रामे आसीत् कश्चन दुर्बलकायः। शरीरशक्तिहीनताकारणतः सः भृतिकार्यं न प्राप्नोति स्म। सः देवं प्रार्थितवान्, भगवन्, मम उदरपूरणाय काञ्चित् व्यवस्थां परिकल्पयतु कृपया इति। तस्यां रात्रौ तस्य स्वप्ने प्रत्यक्षीभूय भगवान् अवदत्, शिलानोदनं कुरु इति। तस्य गृहस्य समीपे काचित् महाशिला आसीत्। सः निर्धनः तस्याः नोदनम् आरब्धवान्। शिला तु महाकारा आसीत्, अतः सः तां कम्पयितुम् अपि न शक्तवान्। तथापि भगवतः आदेशं पालयितुम् इच्छन् सः स्वस्य प्रयत्नं न परित्यक्तवान्। एवमेव कानिचन दिनानि गतानि। जनाः तस्य प्रयत्नं दृष्ट्वा उपहासवचनानि उक्तवन्तः। तां महाशिलां कम्पयितुम् अपि न शक्नोति भवान्। एतस्याः नोदने प्रवृत्तः भवान् मूर्खः एव इति। एतत् श्रुत्वा अपि निर्धनः स्वस्य प्रयत्नं तु न परित्यक्तवान्। एवमेव मासत्रयम् अतीतम्। तदीयः शिलानोदनप्रयत्नः तु व्यर्थः एव आसीत्। अतः सः नितरां खिन्नः। स्वस्य दौर्भाग्यं स्मरन् एकदा सः निद्राम् अकरोत्। तस्य स्वप्ने देवः पुनः प्रत्यक्षः अभवत्। तं दृष्ट्वा सः निर्धनः, देव, व्यर्थकार्ये भवता अहं योजितः। तद् कृतवता मया उपहासपात्रता प्राप्ता इति अवदत्। तदा देवः उक्तवान्, भोः, भवतः परिश्रमः व्यर्थः न, अतः अलं चिन्तय। तदा क्रुद्धः निर्धनः अवदत्, मया 2-3 मासान् यावत् शिलानोदनं कृतं, किन्तु शिला न अकम्पत अपि। तां नोत्तुं मया कृतः प्रयासः किं व्यर्थः न इति। सा महाशिला भवता कम्पयितुं न शक्या इति अहं जानामि एव। नोदनात् शिला लवमात्रेणापि न अकम्पत इति तु सत्यं, किन्तु मासत्रयं यावत् भवता यः नोदनप्रयासः कृतः, ततः भवतः हस्तौ पादौ स्नायवश्च शक्तियुताः जाताः, भवता दृढकायता प्राप्ता, अतः यत्किमपि कार्यं कर्तुं समर्थः भवान्। मया एतदेव इष्टं, न तु शिलायाः अपसारणम् इति अवदत् भगवान्।